वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयश्च प्रयश्च। अहं दूरदृष्टे पदाम्बोजयुग्म प्रणामे चयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवाफलं त्वं प्रयश्च प्रयश्च प्रभो वेङ्कटेश। अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोर्परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तक्षान्ति संवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादि।